इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्द झाः आदौ मुख्य वार्ताः प्रधानमन्त्री नरेन्द्र मोदी पारदर्शी कराधानाय सत्यनिष्ठानां सम्मानम् इति किञ्चित् आन्तर्जालिकं पटलमेकम् उद्घाटयत्। श्रीमोदी प्रावोचत् यत् करप्रणालीं यथाशक्ति सरलां निष्पक्षां च विधातुं प्रयत्यते। कोविड परीक्षणस्य नूतनः अभिलेखः देशे एकस्मिन् दिने प्रायशः 30,000+ परीक्षणानि जातानि। अपि च राजस्थान विधानसभा सत्रम् अद्य प्रभृति समारभते। वार्ताः विशदीकृत्य प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् देशस्य कराधान प्रणाली फेसलेस असेसमेंट विधि युक्ता अर्थात् करदातृ निरीक्षणाधिकारीयभिज्ञान रहिता भविष्यति। अयं विधिः करदातृ भय निवारकः निष्पक्षश्च भविष्यति। श्रीमोदी गतवासरे नवदिल्ल्यां दृश्य श्रव्य संवाद तन्त्र माध्यमेन पारदर्शी कराधानाय सत्यनिष्ठानां सम्मानम् इति किञ्चित् आन्तर्जालिकं पटलमेकम् उदघाटयत्। श्रीमता मोदिना उक्तं यत् करदातृणां भ्रान्ति निवारणं तेषां समस्यानां समाधानं च प्रशासनस्य दायित्वं भवेत्। प्रविधयः नियमाश्च नितरां सरलाः स्युः। प्रधानमन्त्री प्रावोचत् यत् करप्रणालीं यथाशक्ति सरलां निष्पक्षां च विधातुं प्रयत्यते। तेन उदीरितं यत् राष्ट्रस्य विकासे सत्यनिष्ठ करदातृणां भूमिका नितरां महत्वाधायिनी भवति। अतः तान् प्रति कराधिकारिणां व्यवहारः गरिमायुतः भवेत्। अपि च जनाः अपि जानीयुः यत् करप्रदानं तेषां दायित्वम् अस्ति। श्रीमोदी अवोचत् यत् कर परिष्कार प्रतिबद्धता कारणात् भारते वैदेशिक निवेशकानां विश्वासः अतितरां प्रवर्धितः अस्ति। असौ प्रत्यपादयत् यत् कर परिष्कारः काचित् तादृशी प्रक्रियास्ति या सततं प्रवर्तते। अपि च प्रशासनम् एतदभिलक्ष्य कार्यरतम् अस्ति। तेन एतदपि उदीरितं यत् विगत षड् वर्षावधौ देशे करदातृणां संख्या प्रवर्धितास्ति। कोविड परीक्षणस्य नूतनः कश्चन अभिलेखः समक्षम् आगतोऽस्ति। देशे एकस्मिन् दिने प्रायशः 30,000+ परीक्षणानि जातानि। अपरतः अन्याभिलेखानुसारि एकस्मिन्नेव दिने 83,350,000 कोविड रोगिणः स्वस्थीभूताः। देशे अधुनावधि प्रायः 17,00,000 संख्याकाः रोगिणः पूर्णतया स्वस्थाः संवृत्ताः। केन्द्रीय स्वास्थ्य मन्त्रालयस्य एकेन अधिकारिणा उक्तं यत् केन्द्र राज्य केन्द्र शासित प्रदेश प्रशासनानां सामूहिक प्रयास कारणात् अयं सुपरिणामः दृग्गोचरी भवति। तेन उक्तं यत् निरीक्षणाभिज्ञानोपचार कार्यनीतेः अनुसरणादेव एतत् सर्वं शक्यम् अभवत्। ध्यातव्यमस्ति यत् देशे कोविड ऊनविंशति संक्रमणात् मुक्तिम् आप्तवतां जनानां प्रतिशतता एधित्वा 70.77% संवृत्तास्ति। कोविड मृत्युमितिश्च अपचीय 1.96% संजाता। अपरतः केन्द्र शासनम् अनारतं राज्य केन्द्र शासित प्रदेशेभ्यः औषधाच्छादकोपकरणानि उपपादयति। राजस्थान विधानसभा सत्रम् अद्य प्रभृति समारभते। विगतैकमासात् तत्र राजनैतिक संकटं गभीरायते। सत्रारम्भात् प्राक् रणनीति निर्धारणाय गतदिने भारतीय जनता पार्टी कांग्रेस विधायक दलानाम् एकम् उपवेशनं जयपुरे समायोजितम् इति वार्ताः।